पाण्डवानीकं दूरं दुर्योधनस्तदा आचार्योपसंगम्य राजा वचनमब्रवीत् पश्येतां पाण्डुपुत्राणाम् आचार्यामहतीक्षं शूरां नृपडपुत्रेण तव शिष्येन जीवता अत्र शूरा महेश्वासाः विवादं समाहितः विदानो विराटस्य नृपडस्य महारथः दुष्टकेतुचेकितानः काशीराजस्य वीर्यवान् पुरुजित्कुण्डिभोजस्य शैव्यस्यानं पुङ्गवः दुरामर्त्यस्य विभ्रान्तः उत्तमौजास्य वीर्यवान् सौभद्रो द्रौपदेयाश्च सर्व एव महारथाः अस्माकं विशिष्टाय तानि बोधानि चोतमः मायया गुणसेव्यस्य संज्ञातं तां ब्रवीमि भवान् भीष्मस्य कर्णस्य कुम्भस्य समितिञ्जयः अश्वत्थामविकर्णस्य सोमदत्ती तथैव च अन्ये च बहवः शूराः मनते जीविताः नानाशस्त्रप्रहरणाः सर्वे युद्धविशारदाः अपर्याप्तं तदस्माकं बलं भीष्मापि रक्षितं पर्याप्तं विडमेतेषां बलं भीमापि रक्षितम् अयनेषु सर्वेषु यदा भागामवस्थिताः भीष्ममेवापि रक्षन्तु भवन्तु सर्वे एव हि तस्य सञ्जने हर्षं कुर्वन्तः पितामहः सिंहनादं विनिर्योजैः शकाण्डरोत्पदापवन् गोमुखाः ससैवाभ्यहन्यन्ता शब्दः सुलो भवति ततश्वेते हये मतीसन्तनेषितौ माधवः पाण्डवस्यैव दिव्यो शङ्को प्ररक्षतुः पाञ्चजन्यं ऋषिकेशः देवरथं धनञ्जयः पौर्णं जन्मो महाशङ्कं भीमकर्मा मृगोदरः अनन्तविजयं राजा कुन्तीपुत्रो युधिष्ठिरः नकुलस्य देवस्य सुघोषामणिपुष्पकौ काश्यश्च परमेश्वासः शिखण्डी च महारथाः दुष्टनिम्नो विराटस्य सात्विकस्य पराजितः द्रुपदो द्रौपदेयाश्च सर्वशः प्रतिवीपते सौभद्रस्य महाबाहुः शङ्काण्डरुत्पदक्षतु सघोषो राजराष्ट्राणां हृदयादित्यधारयति नभश्चापतिविजैव दुर्लो व्यपनादेन अतव्यस्थितान् विश्वादातराष्ट्राङ्गव्यर्थजः प्रवृत्ते सम्पादे धनुर्युद्धमे माधवः ऋषिकेशं तदा वाक्यमिदमः निपते अर्जुन उवाच सेनयोर्वयोर्मध्ये स्थापयमेषितं यावदेतानीक्षेमं योरुकामानवस्थितं कैमया सह योद्धव्यम् अस्मिन् रणसमुद्यमे योत्समानानवेक्षेमं नरेते तत्समागताः दातराष्ट्रस्य निर्बुद्धेः देव्या चिकित्सवः सञ्जय उवाच एवमुक्तो ऋषिकेशः गुडाकेशेन भारत सेनयोर्वयोर्मध्ये स्थापयित्वा रथोत्तमं भीष्मद्रोणा प्रमुखतः सर्वेषां समनिरीक्षितान् उवाच पश्येतान् सर्वेतान् शृणीति तत्र पश्यस्थितान् मातः पितॄणतः पितामहः आचार्यान् मातुरान् भ्रातॄन् पुत्रान् पौत्रान् चिकित्सत शिशूरान् सुहृदस्यैव उभयोरपि नास्तीक्षकौन्तेयः ब्रह्मतूर्णमस्थितः कृपया पर्याविष्टः श्रीनलिनमब्रवीत् अर्जुन उवाच दृष्ट्वेमं स्वजनं कृष्णाय युष्टुं समुपस्थितं सीदन्ति मम गात्राणि मुखं च परिशुष्यति प्रतिष्ठा शरीरे मे रोमहर्षस्य जायते दादीवं संश्रुते हस्तात् वक्षेः परिदह्यते न च शक्नोम्यस्तात् प्रभृतिव च मे मनः निमित्तानि च पश्यामि विपरीतानि केशव तच्छ्रेयं पश्यामि हत्वा स्वजनमाहवे न काङ्क्षे विजयं कृष्ण न च राज्यं सुखानि च किन्नो राजेन गोविन्द विभोगे जीवितेन वा येषां मध्ये काङ्क्षितं नः राजभोगासुखानि च तैमेव स्थिता युगे प्राणास्त्यक्त्य रणानि च आचार्यः पितरः पुत्राः तथैव च पितामहाः मातुला श्वशुरः पौत्राः शालासन्मन्निरक्षितम् एतान् हन्तुमिच्छामि यतोऽपि मधुसूदनम् अपि त्रैलोक्यराज्यस्य हेतोः किन्तु महीकृते निहत्य दातराष्ट्राणः का प्रीतिस्या जनार्दन पापमेवाश्रये तस्मान् अद्वैतानाथतायनः तस्मान् माता वैकुण्ठं दातराष्ट्रास्म बान्धव स्वजनं मे गतं हत्वा सुनीनश्याम माधव यद्यप्येतेन पश्यन्ति लोगोपहति चेतसः कुलक्षय प्रदोषं पुत्रद्रोहे च पातकं कथं लभ्येयमस्माभिः मापादस्मानि वर्धितुं कुलक्षयकृतं दोषं भविष्यद्भ्यो जनार्दन कुलक्षय प्रणश्यन्ति कुलधर्मा सनातनाः धर्मे रसे कुलं कृष्णम् अधर्मो विवर्जितः अधर्मा भवान् कृष्णः भविष्यन्ति कुलस्यः श्रीकृष्णासु आश्रयः जायते वा शङ्करः शङ्करो नरकाय
पतन्तीतरोगेषां मतपिण्डो न कव्यः दोषैरेतैः कुलज्ञानां वर्णसङ्करकारकैः वृक्षादित्यजातिधर्माः कुलधर्माश्च शाश्वताः वृक्षधर्माणां मनुष्याणां जनार्दनं नरकेयधर्मासुरा भवतीत्यनुशुश्रुमा अहो वद महत्पापं कर्तुं स्थावयं वैद्राग्यसूलोकेन हन्तुं स्वजनं मुदिताः यदि मामा प्रतीकारमशस्त्रं शस्त्रपाणयः धातराजरणे हन्तुं तन्मे क्षेमतरं भवेत् सञ्जय उवाच एवं वाचनसङ्ख्ये रथोपस्तुमाशुः विसृज्य शशरं चापं मोक्षं विघ्नमानसः ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे